साक्षात् ब्रह्म तस्मै श्री गुरवे नमः। ओम ओम प्रवेशानन्तरम् आत्मनः संसारित्वमिति न वक्तव्यम् इति शीर्षिका। तत्र 125 भाष्यभागं पठामि। ಈಗ ಹಲೋ ಈಗ ಹಲೋ ಮರೇನು ಮಾಡೋದು ನನ್ನದು ಇರೋದೇ ಹಾಗೆ. ಹಲೋ ಈಗ ಓಕೆ. ಈಗ प्रवेशः उपपद्यते न उपपद्यते इति तिष्ठतु तावत्। प्रविष्टानां तदन्यन्यत्वात् संसारित्वम् इति परस्यैव संसारित्वम् इति आक्षेपकः। तस्य परिहारः ब्रूते श्रुत्यनुगुण्येन अशनायाद्यत्ययश्रुतेः। श्रुति अशनायाद्यतीतः इति आत्मानं ब्रूते। तेन आत्मा अशनायाद्यतीतश्चेत् संसारी कथं भवति? अनन्तरं सुखित्वदुःखित्वादि दर्शनात् पश्य सुखित्वं दुःखित्वमपि अनुभवे दृश्यते इसेस् तस्यापि निषेधं करोति शास्त्रं। सुखित्वदुःखित्वादीनामपि निषिध्य ब्रूते न लिप्यते लोकदुःखेन बाह्यः इति। ओके, अत्र पश्य अनुभवसि अशनाया पिपासे सुखित्वदुःखित्वे च एते अनुभवसिद्धे प्रत्यक्षानुभवसिद्धे। श्रुति तां निषेधेत्, एतान् गुणान् निषेधेत्, किन्तु स निषेधः प्रत्यक्षविरुद्धः। प्रत्यक्षविरुद्धश्चेत् प्रत्यक्षादिविरोधात् अयुक्तमिति चेत् प्रत्यक्षादिविरोधात् अयुक्तं न। अत्र विषयं पश्य। वयं किञ्चित् जानीमः, अन्यः किमपि अज्ञातम् उपदिशति तद् ज्ञातुं शक्यते। शास्त्रेण वा आप्तपुरुषो वा किमपि अज्ञातं ब्रूते ज्ञातुं शक्यते। किन्तु यदा अन्यथा गृह्णाति प्रत्यक्षादि अनुभव विरुद्धं चेत् किं कार्यम्? एतत् अद्वैतविरेव स्पष्टम् अवगम्यते। अन्ये मन्यन्ते शास्त्रम् अज्ञातं ब्रूते, अज्ञातं ब्रूते शास्त्रं तावदेव। ಅಂದರೆ ಲೌಕಿಕ ಅನುಭವ ಸಿದ್ಧಂ ಯದಸ್ತಿ ತತ್ ಅನುಭವಾತ್ ಭಿನ್ನಾನುಭವಂ ಭೂತೆ। लौकिके लोके कश्चन अनुभवो अस्ति, तद् अनुभवात् भिन्नानुभवं भूते। अधुना एकः अनुभवो अस्ति, स शास्त्रेण उपदिष्टः अन्यानुभवः अधुना न वर्तते। एतस्य अनन्तरं शरीरत्यागानन्तरं परलोकं गत्वा तस्य नूतन अनुभवो जायते। एतदेव ಅಂದರೆ ज्ञानम् अज्ञानम् एतदेव अंगीकुर्वन्ति अन्यदार्शनिकाः। अद्वैतिभिरेकैरेव उच्यते अज्ञानं नाम अध्यासः। अध्यासे सति किं भवति? अस्माकम् अनुभवे देहेन्द्रियादि अहमस्मि, सुखदुःखी अहमस्मि इति अनुभवो अस्ति। शास्त्रेण किं वक्तव्यं? शास्त्रं त्वं दुःखी नासि, अशनायादि रहितः त्वमसि इति उपदिष्टे किं भवति? दुःखरहित आत्मा अन्यो अस्ति इति अवगन्तव्यम्। अहं दुःखी इति मम अनुभवः। तदा तद्वाक्यम् आत्मा दुःखरहितः अशनायादिरहितः इत्युक्ते कथम् अवगन्तव्यं? त्रिधा अवगन्तुं शक्यते।
अयमात्मा दुःखी संसारी चेत् दुःखरहितः आत्मा इत्युक्ते किं मन्तव्यं, कथम् अवगन्तव्यं? दुःखरहित आत्मा अन्यः, अहं दुःखसहित आत्मा, अहं दुःखसहित आत्मा, दुःखरहित आत्मा अन्यः इति एकं व्याख्यानं. दिस् इस् वन् इंटर्प्रिटेशन्. मम अनुभवे अहं दुःखी इति अनुभवो अस्ति. अशनायादि ಅಂದರೆ क्षुधापिपासवान् अस्मि, सुखी दुःखी अस्मि. सुखदुःखरहितः क्षुधापिपासरहितः आत्मा इत्युक्ते स आत्मा मम अनुभवविरुद्धः. मम अनुभवविरुद्धश्चेत् किं कार्यं? स आत्मा अन्यः इति मन्यते इति. दिस् इस् वन् इंटर्प्रिटेशन्, एकं व्याख्यानं. द्वितीय अर्थः कः? अधुना तु अहं दुःखी अस्मि, अधुना तु अहं क्षुधापिपासावान् अस्मि, किन्तु अनन्तरम् अस्य देहस्य पतनानन्तरम् अस्य मनसः त्यागानन्तरम् अन्यं देहं धारयामि, अन्यं मनः धारयामि, अन्यत् शरीरं तत्र वैकुण्ठयोग्यं शरीरं धारयामि. तत्र सुखदुःखरहितं किमुच्यते, क्षुधापिपासादिरहितम् अन्यद् रूपं धारयिष्यामि इति भवति. द्वितीय अर्थः आत्मा सुखदुःखरहितः अशनाया पिपासरहितः इति उपदिष्टे तस्य उपदेशस्य द्वितीय अर्थः अस्यैव आत्मनः अनुभवान्तरं कालान्तरे देशान्तरे अन्या स्थितिः भविष्यति इति द्वितीय अर्थः. एतमेव अर्थम् अन्यैः गृहीतः, अयमेव अर्थः अन्यैः गृहीतः. किन्तु अद्वैतिनः ब्रुवन्ति यद्यपि अहं देहवान् देहधारी सुखदुःखी अशनाया पिपासावान् इति यद् भाति तस्य भ्रान्तित्वमुच्यते. अतएव अनुभवविरोधे सत्यपि अस्य भ्रान्तित्वात् विरोधो न भवति. अयम् अद्वैतिभिरेव उच्यते. अधुना विद्यमान अनुभवः भ्रान्तिसिद्धः. अधुना यत् सुखी दुःखी अस्मि, अशनाया पिपासावान् अस्मि इति यो अनुभवः जायते, अनुभवः अस्ति, अयम् अनुभवः भ्रान्तिसिद्धः. भ्रान्तिसिद्धम् अपनीय भ्रान्तिरहितं निजस्वरूपं वास्तविकम् उपदिशति. अतएव वास्तविक अनुभवः भ्रान्तिसिद्ध अनुभवात् विरुद्ध एव भवति. भ्रान्तिसिद्धं विहाय नित्यसिद्धम् अवगच्छेत्. ते प्रमाणं भ्रान्तिम् अपनयति. भ्रान्तिं परिहृत्य अभ्रान्तं सत्यमुपदिशति इति अद्वैतिनाम् अभिप्रायः. अतएव अविद्या इत्युक्ते भ्रान्तिरेव अविद्या. अतएव भ्रान्तिकाले तत् सत्यमिव भाति. सुखी दुःखी अहमस्मि, अशनायादि पिपासावान् अस्मि इति सत्यमिव भाति भ्रान्तिकाले. तथापि तस्य भ्रान्तित्वात् तदपनेतुं शक्यते. तदपनीय अभ्रान्तस्वरूपं भ्रान्तिरहितवास्तविकस्वरूपम् अवगम्यते. अतएव अविद्या नाम भ्रान्तिः, विद्या नाम भ्रान्तेः अपनयः, भ्रान्तेः निवृत्तिः, बाधः, भ्रान्तेः बाधः इति. अविद्या इत्युक्ते अध्यासः, विद्या इत्युक्ते भ्रान्तेरपनयः बाधः, अध्यासस्य बाधः इति अद्वैतिनः एव अङ्गीकुर्वन्ति. अयमपि मुख्यभेदः लेखितव्यः अस्माभिः. अन्ये अद्वैतेतरे जनाः अविद्या इत्युक्ते अज्ञानं मन्यन्ते, अवेदनं, ज्ञानाभावः. शास्त्रं किमुपदिशति? यत् अस्मत् अनुभवे नास्ति तत् नूतनानुभवम् उपदिशति. स विषयः अन्यः, अयं विषयः अन्यः. अतएव एते मन्यन्ते अनुभव प्रत्यक्षादिविरुद्धम्. अत्र वाक्यं पश्य, प्रत्यक्षादिविरोधात् अयुक्तमिति चेत् शास्त्रं यदुपदिशति तत् अनुभवविरुद्धमस्ति, प्रत्यक्षाद्यनुभवविरुद्धमस्ति. अतएव शास्त्रमेव अयुक्तं. पश्य पूर्वपक्षे,
शास्त्रमेव अयुक्तं तर्हि शास्त्रं कथमुपदिशेत् तस्य अभिप्रायेण पूर्वपक्षिणः अभिप्रायेण शास्त्रं कथमुपदिशति किमुपदिशति अस्मत् अनुभवे यदस्ति अस्मत् अनुभवे अनुभवः यो अनुभवः अस्ति तस्मात् अनुभवात् भिन्नम् अनुभवम् उपदिशेत् इमम् अनुभवं न निन्दति एवं मन्यन्ते किन्तु अद्वैतिभिरेव उच्यते यो अनुभवत्वेन भाति स एव भ्रान्तिः भ्रान्तिरपि अनुभववत् भाति भ्रान्ति अनुभवोऽपि भ्रान्तिर्भवेत् अनुभवोऽपि भ्रान्तिर्भवितुमर्हति तं बाधित्वा अबाधितम् अनुभवं सत्यम् उपदिशति बाधनीय अनुभवोऽपि बाधितुं शक्यते अनुभवोऽपि बाधितुं शक्यते बाधनीय अनुभवः एकः अबाध्यानुभवः अन्यः बाधनीय अनुभवः भ्रान्तिसिद्धः अत एव तदज्ञानम् अबाधित अनुभवः सत्यज्ञानं सत्यं भवति अबाधित अनुभवः बाधनीय अनुभवः बाध्यानुभवः बाध्यानुभवः एव अध्यासः तत् बाधात् पूर्वं सत्यवद् भाति बाधात् पूर्वं सत्यवद् भाति बाधिते सति तन्मिथ्या इति ज्ञायते अयं तु अद्वैतिनामेव विशेषः ते अध्यासः एव अज्ञानमिति ते न मन्यन्ते अध्यासः एव अज्ञानं तस्य बाधः ज्ञानम् इति अद्वैतिनः ब्रुवन्ति ते मन्यन्ते यो यो अनुभवः अस्ति स सत्य एव शास्त्रं यदुपदिशति अस्मात् भिन्नानुभवम् उपदिशति इमम् अनुभवं भ्रान्तिं न ब्रूते इति तेषाम् अभिप्रायः ಅಂದರೆ भ्रान्तिमेव अविद्या इति नावगतं तेषाम् अत एव भाष्यकारः विशेषतया अध्यास एव अविद्या व्याख्यानकाराः किं मन्यन्ते अध्यास अविद्या न भवति किमपि भावरूप अविद्या भवति इति अज्ञातम् उपदिशति ब्रह्म ब्रह्मत्वम् अस्माकम् अनुभवे नास्ति अज्ञातब्रह्म अद्वितीय ब्रह्मानुभवः अज्ञानिजीवस्य अनुभवे नास्ति स नूतन अनुभवः जायेत एवं मन्यन्ते अयं महान् दोषः सच्चिदानन्देन्द्रस्वामिनां वैशिष्ट्यमिदम् अविद्याविषये विद्या का इति भाष्यानुगुण्येन अविद्यायाः वास्तविकार्थः अनुभवसम्मतार्थः भाष्यसम्मतार्थम् उद्धृत्य तत् अन्यव्याख्यानं नैयायिकसाङ्ख्यादीनां साम्यं वहति नैयायिकसाङ्ख्यादिभिः द्वैतादिभिः साङ्ख्यं वहति अन्यद् व्याख्यानम् अविद्याशब्दस्य अर्थः अज्ञानमिति विद्याशब्दस्य अर्थः ज्ञानमिति अज्ञातस्य ज्ञानमिति अज्ञातस्य ज्ञानमेव ज्ञानम् इति मन्यन्ते किन्तु अद्वैते अज्ञातस्य ज्ञानं न यत् ज्ञानमिव भाति तस्य बाधः ज्ञानं ज्ञातमिव यद् भाति स अध्यासः तस्य बाधः ज्ञानम् ಈಗ ವ್ಯತ್ಯಾಸ ಗೊತ್ತಾಯ್ತಾ ಇದು ಸ್ವಾಮೀಜಿ ಪ್ರತ್ಯೇಕವಾಗಿ ಉದ್ಧರಿಸಿದ್ದು ಇದೆ ದ ವೆರಿ ಕಾನ್ಸೆಪ್ಟ್ ಆಫ್ ಅವಿದ್ಯಾ ಉದ್ಧರಿಸಿದ್ದಾರೆ ಇವರು ಏನು ಹೇಳ್ತಾರೆ ಅಧ್ಯಾಸ ಯಾವುದಾದರೆ ಏನು ಅವಿದ್ಯೆ ಅಲ್ಲವೇ ಸಾಕು ಎಂದು ಮಹಾನ್ ಭೇದೋ ಅಸ್ತಿ ಅಧ್ಯಾಸೋ ವಾ ಮೂಲಾವಿದ್ಯೋ ವಾ ಕೋ ಭೇದಃ ಸರ್ವೋಪಿ ಅವಿದ್ಯಾ ಏವಂ ಮನ್ಯಂತೆ तथा चेत् को भवति अनुभवविरुद्धो भवति अनुभवविरुद्धो न भवति किम् अनुभवविरुद्धश्चेत् किं वक्तव्यं नैयायिकादयः मन्यन्ते अनुभवविरुद्धत्वात् तस्य वाक्यस्य अर्थः तथा न भवेत् किमपि नूतन अनुभवः अभिनव अपूर्वानुभवत्वेन तस्य अर्थः अनुभवान् किमुच्यते अपूर्वम् अनुभवम् उपदिशति इति मन्तव्यम् अपूर्व अनुभवः जायते इति अद्वैतिनः एकः एव मन्यन्ते अपूर्व अनुभवः न जायते अयम् अनुभवः भ्रान्तित्वात् बाध्यते स्वतः सिद्धं ज्ञायते बाधपूर्वकं वास्तविक अनुभवः ज्ञायते
वास्तविक अनुभवः ज्ञायते इति अद्वैतीनां वैशिष्ट्यं। व्याख्यानकाराः किञ्चित् किमुच्यते अन्यपक्षं गृहीत्वा किञ्चित् अद्वैतीनां पक्षं गृहीत्वा किञ्चित् मिश्रणं कृतं तत् मूलाविद्याप्रक्रियायाम्। अज्ञातं ब्रह्म वदन्ति, पुनरपि ज्ञातमेव मन्यन्ते, पुनरपि अज्ञातं वदन्ति। एवम् अन्यथा किञ्चित् किमुच्यते व्यामोहं कुर्वन्ति। अत एव श्रीचरणैः तत् स्पष्टं क्रियते। अधुना सिद्धानुभवः पूर्वसिद्धानुभवस्तु भ्रान्तिरेव, भ्रान्तिं बाधित्वा स्वतःसिद्ध अनुभवम् उपदिशति। अष्टे। प्रत्यक्षादि विरोधात् अयुक्तम् इति चेत् वाक्यं पश्य। इत्तत् नैयायिकानां पक्षः। प्रत्यक्षादि विरोधः, प्रत्यक्ष आदिपदेन मीमांसकाः जीवं प्रत्यक्षं मन्यन्ते, नैयायिकाः जीवभावम् अनुमेयं मन्यन्ते। अस्मत् द्वैतविशिष्टाद्वैतिनः आत्मानं किमुच्यते प्रत्यक्षं मन्यन्ते अथवा अनुमेयं मन्यन्ते अथवा शास्त्रप्रमाणगम्यं मन्यन्ते इति कथम् इति अहमपि न जाने, अवगन्तव्यः। जीवात्मा कथं ज्ञायते, जीवात्मा कथं ज्ञायते, तेषां पक्षः द्रष्टव्यः। नैयायिकास्तु अनुमानेन जीवस्य सुखदुःखित्वं जीवस्य అంటే సంసారీ జీవः, जीव एव संसारी आत्मा, संसारी आत्मा कर्ता भोक्ता सुखी दुःखी अशनाया पिपासावान् इति यो अनुभवः अस्ति, अयम् अनुभवः प्रत्यक्षेण गम्यते इति मीमांसकाः, अनुमानेन गम्यते इति नैयायिकाः। अत एव प्रत्यक्षादिविरोधः इत्युक्ते प्रत्यक्ष अनुमानेन जीवभावः ज्ञायते, जीवात्मा ज्ञायते। अत एव शास्त्रं यद् ब्रवीति तत् प्रत्यक्ष अनुभवसिद्ध आत्मविरोधं भवति। अत एव किं भवेत्, तत् अयुक्तं, शास्त्रमेव अयुक्तम् इत्युक्ते शास्त्रवाक्यम् अन्यथा वर्णयितव्यः, शास्त्रवाक्यस्य अर्थः अन्यथा करणीयः। अन्यथा इति कथं, यथा मयोक्तम्, अत आत्मा एव अन्य आत्मा इति मन्तव्यः इति। प्रत्यक्षसिद्धस्तु जीवात्मा सुखी दुःखी। यदि शास्त्रं ब्रूते अन्य आत्मा दुःखरहितः इत्युक्ते स आत्मा अन्यः अयमात्मा अन्यः इति आत्मद्वयं कुर्वन्ति। ऐदर् आत्मद्वयं कुर्वन्ति अथवा आत्मनः एव अवस्थाद्वयं कुर्वन्ति। विशिष्टाद्वैतिनः अवस्थाद्वयं कुर्वन्ति, द्वैतिनश्च आत्मद्वयं कुर्वन्ति। आत्मद्वयं वा ते अपि अवस्थाद्वयं वा कुर्वन्ति। अद्वैतिनः एक एव, आत्मनि अवस्थाद्वयं नास्ति, आत्मद्वयं नास्ति। तस्यैव आत्मनः भ्रान्तिदृष्टिः वास्तविकदृष्टिः इति दृष्टिभेदमात्रम्। भ्रान्तिदृष्ट्या संसारिवत् सुखदुःखिवत् भाति, भ्रान्तिदृष्ट्या सम्यक् दृष्ट्या यथावत् ज्ञायते। अत एव दृष्टिभेदः एव संसारित्वम्, न तु संसारी आत्मा अन्यः मुक्त आत्मा अन्यः इति आत्माद्वयं नास्ति, अथवा आत्मनः अवस्थाद्वयं नास्ति। भेदः अवगतः। व्याख्यानकाराः किं मन्यन्ते, व्याख्यानकाराः अद्वैतित्वात् ते अपि भाष्यकारवत् सच्चिदानन्देन्द्रस्वामिवत् एव ब्रुवन्ति, किन्तु किञ्चित् प्रक्रियायां तेषां प्रक्रियावत् गृह्णन्ति। तात्पर्ये अन्ततो गत्वा सर्वं कल्पितत्वात् अविद्या, अत एव ज्ञानेन तद् बाध्यते इति। किन्तु कथनकाले प्रक्रियाकाले अविद्या किमपि अस्ति, तत् ज्ञानेन नाश्यते, नूतन अद्वैतानुभवः जायते। आदौ अद्वितीयात्मा स्वतःसिद्धः इति ब्रुवन्ति, पुनरपि स अद्वितीयात्मा अस्मदनुभवे नास्ति, जीवस्य सामान्यानाम् अनुभवे नास्ति, नूतन अनुभवः जनितव्यः इति वदन्ति। ಅಂದರೆ ಜೀವಸ್ಯ ಅನುಭವೇ ಅದ್ವೈತಂ ನಾಸ್ತಿ, ಜೀವಸ್ಯ ಅನುಭವೇ ದ್ವೈತಮೇವ ಅಸ್ತಿ ಇತಿ ವದಂತಿ. ಪುನರ್ವದಂತಿ ಅದ್ವೈತ ಆತ್ಮ ಸ್ವತಃಸಿದ್ಧಃ ಇತಿ. ಅಂದರೆ ಕಿಂಚಿತ್ ಮಿಶ್ರಣಂ ವ್ಯಾಮೋಹ ಭವತಿ, ಅದು ಕಂಡು ಬರ್ತದೆ ವ್ಯಾಖ್ಯಾನಕಾರರಲ್ಲಿ. ಏತತ್ ಉದ್ಧರಣಾಯ,
एतस्य दोषस्य परिमार्जनायैव श्रीचरणानां व्याख्यानं श्रीचरणानां किमुच्यते प्रक्रियोपदेशः भाष्यानुगुण्येन प्रक्रियोपदेशः भाष्यानुगुण्येन नूतनव्याख्यानम् आनीतम् प्रत्यक्षविरुद्धं न भवति यत् प्रत्यक्षसिद्धं स एव भ्रान्तिः इति वक्तव्यं प्रत्यक्षसिद्धं भ्रान्तिर्भवति चेत् प्रत्यक्षमति प्रमाणं प्रत्यक्षं प्रमाणम् आत्माश्रुतिप्रमाणम् अत एव एकं प्रमाणम् अन्यप्रमाणस्य विरोधी भवति किम् कथं प्रमाणयोः प्रमाणयोः नै प्रमाणाभ्यां गृहीतं चेत् प्रमाणं च ज्ञानबोधकम् एकेन प्रमाणेन उक्तम् अज्ञानं भवति अन्येन प्रमाणेन उक्तं ज्ञानं भवति किम् तर्हि प्रमाणमपि प्रत्यक्षप्रमाणमपि अज्ञानमुपदिशति प्रत्यक्षप्रमाणगम्यं चेत् जीवभावः तत् अज्ञानं कथं भवति प्रत्यक्षप्रमाणं चेत् जीवभावः तद् अज्ञानं कथं भवति अल्लवे ಅಂದರೆ ಪ್ರಮಾಣೇನ ಯದ್ ಜಾಯತೆ ಜೀವೋಹಂ ಕರ್ತಾ ಭೋಕ್ತಾಹಂ ತತ್ ಅಜ್ಞಾನಂ ಚೇತ್ ಭ್ರಾಂತಿಶ್ಚೇತ್ ತರ್ಹಿ ಪ್ರಮಾಣಮಪಿ ಭ್ರಾಂತಿಮುಪದಿಶತಿ ತರ್ಹಿ ಪ್ರತ್ಯಕ್ಷ ಪ್ರಮಾಣಂ ಕಿಮರ್ಥಂ ಭ್ರಾಂತಿಮುಪದಿಶತಿ ಅಂದರೆ ಏಕಂ ಪ್ರಮಾಣಂ ಭ್ರಾಂತಿಂ ಅಧ್ಯಾಸಮುಪದಿಶತಿ ಅನ್ಯಂ ಪ್ರಮಾಣಂ ಜ್ಞಾನಮುಪದಿಶತಿ ಕಥಂ ಜಾನೀಯಾತ್ ಕಥಂ ತತ್ ಅಂಗೀಕರ್ತುಂ ಶಕ್ಯತೆ ವಿರೋಧ ಅಲ್ಲವೇ अतएव अत्र उच्यते ते मन्यन्ते अन्येपि द्वैतिनः अन्येपि इत्युक्ते नैयायिकवैशेषिकादयः अनन्तरकाले द्वैतविशिष्टाद्वैतिनः जीवभावस्तु अनुभवसिद्धः अतएव तस्य भोक्तुः दुःखानुभवं सुखानुभवत्वेन परिणमति भोक्तृत्वं तिष्ठति ते मन्यन्ते जीवस्य भोक्तृत्वं तिष्ठति किन्तु सुखानुभवं प्रविहाय दुःखानुभवं प्रविहाय सुखानुभवं वैकुंठे जायते किन्तु कर्ता भोक्ता जीवत्वं तु अस्त्येव सत्यमेव तस्य मिथ्यात्वं कथं सिद्ध्यति केन प्रमाणेन सिद्ध्यति श्रुति प्रमाणेन सिद्ध्यति चेत् अस्माकं प्रत्यक्षम् असत्यं भवति किम् सत्यम् अस्माकम् अनुभवः असत्यमेव अतएव अध्यास विषयः तेषां नास्ति नैयायिकानां नास्ति वैशेषिकानां नास्ति मीमांसकानामपि नास्ति अफ्कोर्स् नैयायिकवैशेषिक उभावपि एक एव मीमांसकानां वैशेषिकानां नास्ति अध्यास विषयः तथा द्वैतविशिष्टाद्वैतिनामपि नास्ति अस्माकमेव वैशिष्ट्यम् अत उभयमपि अवगन्तव्यं प्रत्यक्षप्रमाणेन यद् ज्ञायते तत् प्रमाणगम्यत्वात् सत्यमेव शास्त्रप्रमाणं प्रत्यक्षप्रमाणेन यद् ज्ञायते तस्य विरुद्धं न ब्रूते एकप्रमाणेन ज्ञातस्य अन्यत् प्रमाणम् एकेन प्रमाणेन ज्ञातस्य अन्यत् प्रमाणं तद् विरुद्धं न ब्रूते एतदवगन्तव्यं प्रमाणयोर्विरोधो नास्ति प्रमाणयोर्विरोधो कदाचिदपि नास्ति स्वविषयशूराणि प्रमाणानि प्रमाणविरोधो कुत्रचिदपि नास्ति तर्हि शास्त्रम् आत्मानं सुखदुःखरहितं ब्रूते किन्तु सुखदुःखं तु प्रत्यक्षप्रमाणगम्यं कथं नोच्यते प्रमाणविरुद्धम् अत्र तु शास्त्रं तु प्रत्यक्षप्रमाणेन लब्धज्ञानात् विरोधमेव ब्रूते विरोधं नास्ति इति कथमुच्यते भवता अत्र अवगन्तव्यं पश्य प्रत्यक्षेण ಅಂದರೆ ज्ञात्र प्रमात्र प्रमेयं ज्ञायते ज्ञात्र ज्ञेयं ज्ञायते किन्तु वयं ब्रवीमः वयं ब्रूमः किं तत् वयं ब्रूमः ज्ञातृत्वमेव अध्यस्तमिति आत्मा वस्तुतः आत्मनः ज्ञातृत्वं यदस्ति तत् प्रत्यक्षप्रमाणगम्यं न तत् केवलभ्रान्तिप्रत्ययः अनादि अध्यासः न तत् प्रत्यक्षगम्यः
अध्यासः आत्मनि जीवत्वबुद्धिः कर्ता भोक्ता ज्ञातास्मीति या बुद्धिः सा स्वाभाविक अध्यास न तु प्रत्यक्षप्रमाणेन न ज्ञायते। अध्यासे स्थितः प्रत्यक्षप्रमाणम् उपयुङ्क्ते। पश्य, प्रत्यक्षेण अध्यासो न ज्ञायते, प्रत्यक्षप्रमाणेन అంటే ఇంద్రియ ప్రత్యక్షేన మానస ప్రత్యక్షేన అధ్యాసో న జ్ఞాయతే, ఇంద్రియ ప్రత్యక్షేణ వా మానస ప్రత్యక్షేణ వా అధ్యాసో న జ్ఞాయతే, అధ్యాసే ఏవ ఇంద్రియ ప్రత్యక్షం మానస ప్రత్యక్షం వా భవతి। తి స్వప్నావస్థాయాం స్వప్న పదార్థానాం ప్రత్యక్షం భవతి, స్వప్న పదార్థానాం ప్రత్యక్ష జ్ఞానం స్వప్న అవస్థాయాం భవతి, స్వప్నావస్థావపి స్వప్నావస్థా జ్ఞానమపి స్వప్నాంతర్గత ప్రత్యక్ష గమ్యం భవతి కిం? సి నిఖిల స్వప్నావస్థా జ్ఞానం, నిఖిల స్వప్నావస్థా జ్ఞానం స్వప్నాంతర్గత ఇంద్రియ ప్రత్యక్షం వా మనోప్రత్యక్షం వా మనఃప్రత్యక్షం వా న భవతి। స్వప్నావస్థాయామేవ ప్రత్యక్ష ప్రమాణం భవతి, అధ్యాసే ఏవ ప్రత్యక్ష ప్రమాణం భవతి। అత ఏవ అధ్యాసస్తు స్వాభావిక ప్రత్యయః భ్రాంతి ప్రత్యయః న తు ప్రమాణ సిద్ధం, అధ్యాస ప్రత్యయః న ప్రమాణ సిద్ధః। ఇది అద్వైతినాం వైశిష్ట్యం। సో అహం కర్త భోక్త ఇది వైశేషికైః మీమాంసకైరుచ్యతే, అహం కర్త భోక్త ఇది జీవభావः ప్రమాణసిద్ధः। తర్హి ద్వైతవిశిష్టాద్వైతినः జీవభావం ప్రమాణసిద్ధం మన్యంతే, కథం మన్యంతే ఇది అహం న జానామి। కేన ప్రమాణేన జీవత్వం, జీవత్వం ఇత్యుక్తే కర్తృత్వ భోక్తృత్వం సత్యమితి కేన ప్రమాణేన జానంతి? వయం తు కేచన మన్యంతే కర్మకాండ ప్రమాణేన, కర్మకాండ వాక్యమపి ఆత్మనః కర్తృత్వం భోక్తృత్వం జీవభావం నోపదిశతి। కర్మకాండ వాక్యమపి ఆత్మనః జీవత్వం అథవా జీవభావం నోపదిశతి। కర్మకాండం స్వాభావిక అధ్యాస సిద్ధం, స్వాభావిక అధ్యాస సిద్ధం జీవభావం అనువదతి నోపదిశతి। పశ్య, స్వాభావిక అధ్యాస సిద్ధం భ్రాంతి సిద్ధం జీవభావం, అహం కర్త భోక్త సుఖీ దుఃఖీ అస్మి దేహేంద్రియాది అహం అస్మీతి యా బుద్ధిరస్తి ఇయం బుద్ధి స్వాభావిక భ్రాంతి బుద్ధిరేవ న తు ప్రమాణ సిద్ధః। ఇయం బుద్ధి న ప్రమాణ సిద్ధ కింటు స్వాభావిక సిద్ధ। కుత ఇతి చేత్ ప్రమాతృత్వమేవ అధ్యాస సిద్ధం। సి ప్రమాత ప్రమాణాన్యుపయుజ్య, ప్రమాత ప్రమాణాన్యుపయుజ్య ప్రమేయం జానాతి। వయం బ్రూమహే ప్రమాతృత్వమేవ మిథ్యా ఇది భ్రాంతి ఇది, ప్రమాతృత్వమేవ అధ్యాస ఇది। అత ఏవ అధ్యాసాంతర్గత ప్రమాతుః ప్రమాణేన, ప్రమాతృత్వమేవ అధ్యాస, అత ఏవ అధ్యస్థ ప్రమాతుః ప్రమాణేన ప్రమాతృత్వం జ్ఞాతుం శక్యతే కిం? ప్రమాతృత్వస్య అధ్యాసత్వం, ప్రమాతృత్వస్య అధ్యస్థత్వం ప్రమాత్ర ప్రయుజ్యమాన ప్రమాణేన జ్ఞాతుం శక్యతే కిం? ప్రమాత్ర ఉపయుజ్యమాన ప్రమాణేన ప్రత్యక్షాది ప్రమాణేన ప్రమాతృత్వస్య అధ్యస్థత్వం జ్ఞాయతే కిం? న జ్ఞాయతే। ప్రమాతృత్వమేవ స్వాభావిక అధ్యాస, ప్రమాత ప్రమాణాన్ని ఉపయుజ్య విషయం జానాతి, ప్రమేయం జానాతి। కింటు ప్రమాత ప్రమాణానాం ఉపయోగాత్ పూర్వమేవ ప్రమాతృత్వం సిద్ధం, ప్రమాణానాం ఉపయోగాత్ పూర్వమేవ। ప్రమాణానాం సి జీవభావः ప్రత్యక్షసిద్ధः ఇత్యుక్తే ప్రత్యక్ష ప్రమాణాత్ ప్రత్యక్ష ప్రమాణస్య ఉపయోగాత్ పూర్వం మీమాంసకైరుచ్యతే। ప్రత్యక్ష ప్రమాణేన జీవభావः సిద్ధः इति। నైయాయికాः మన్యంతే అనుమానేన సిద్ధः इति। అత్ర ప్రశ్నో భవతి ప్రత్యక్ష ప్రమాణానాం ప్రయోగాత్ పూర్వం, ಅಂದರೆ మీమాంసకానాం ప్రత్యక్షాత్ పూర్వం। ఓ సమయో జాతः కిం? ఓకే, అద్య కిముಚ್యతే విరామో భవతి, ಕಾಲೇಜ್ ವಿರಾಮೋ ಭವತಿ ಅಥವಾ ರಜಾ? ಇವತ್ತು ರಜೆ ಇಲ್ಲವಾ?
ಓಕೆ ಓಕೆ. ಸೊ ಇದು ಪ್ರತ್ಯಕ್ಷೇನ ಜ್ಞಾಯತೆ ಚೇತ್ ಪ್ರತ್ಯಕ್ಷಸ್ಯ ಉಪಯೋಗಾತ್ ಪೂರ್ವಂ ಪ್ರಮಾತಾ ಭವತಿ ಅಥವಾ ಪ್ರತ್ಯಕ್ಷಾನಂತರಮೇವ ಪ್ರಮಾತೃತ್ವಂ ಜಾಯತೆ. ಪ್ರಶ್ನಃ ತಾನ್ ವಯಂ ಪೃಚ್ಛಾಮಃ, ಅದ್ವೈತಿನಃ ವಯಂ ಪೃಚ್ಛಾಮಃ, ಕಾನ್ ಮೀಮಾಂಸಕಾನ್ ನೈಯಾಯಿಕಾನ್ ಪೃಚ್ಛಾಮಃ. ಪ್ರತ್ಯಕ್ಷ ಪ್ರಮಾಣಸ್ಯ ಉಪಯೋಗಾತ್ ಪೂರ್ವಂ ಪ್ರಮಾತೃತ್ವಂ ಅಸ್ತಿ ನ ವಾ? ಅಥವಾ ಪ್ರಮಾತ ಏವ ಪ್ರತ್ಯಕ್ಷಾದಿ ಪ್ರಮಾಣಾನ್ ಉಪಯುಂಕ್ತೆ ಚೇತ್ ಪ್ರಮಾತ ಪೂರ್ವಮೇವ ಸಿದ್ಧಃ, ಪೂರ್ವಮೇವ ಸಿದ್ಧ. ಅತಯೇವ ते वदन्ति प्रत्यक्षेण प्रमातृत्वं ज्ञायते, जीवभावो ज्ञायते, अनुमानेन ज्ञायते. अनुमानस्य उपयोगात् पूर्वं बालः अनुमानम् उपयोगं कर्तुं शक्नोति किम्? बालः अनुमानं न जानाति, प्रत्यक्षेनैव अहमस्मीति जानाति किम्? अहं जीवोऽस्मीति. अथवा आदौ स्वयं कर्तृभोक्तृज्ञातो अस्मीति तत् अहं प्रत्ययः अथवा प्रमातृत्व प्रत्ययः पूर्वमेव अस्ति. स प्रमाता प्रत्यक्षादि प्रमाणान् उपयुङ्क्ते अल्लवे? तर्हि श्रुतिप्रमाणं किं करोति? कर्मकाण्डश्रुति इत्युक्ते स्वाभाविकप्रमातृत्व या बुद्धिरस्ति जीवबुद्धिः तत् अध्यास एव, तत् अनुवदति नोपदिशति. किन्तु ज्ञानकाण्डं तदपवदति, ज्ञानकाण्डं तत् बाधते, कर्मकाण्डम् अनुवदति नोपदिशति. अतएव जीवभावः न प्रत्यक्षेन गम्यः, न अनुमानेन गम्यः, न श्रुतिप्रमाणेन गम्यः. स्वाभाविक अध्यासः. द्वैतिनः विशिष्टाद्वैतिनः किं मन्यन्ते? श्रुत्या ते प्रत्यक्षेन जीवभावो ज्ञायते मन्यन्ते, अथवा अनुमानेन अथवा श्रुतिप्रमाणेन, अथवा श्रुतिमपि अनुवादमेव मन्यन्ते. अहं न जाने, तद् द्रष्टव्यः. श्रुतिमपि कर्मकाण्डश्रुतिम् अनुवादं मन्यन्ते चेत् ज्ञानकाण्डश्रुतिरपि जीवभावं न निषेधति तेषां पक्षे. कर्मकाण्डः जीवभावम् अनुवदति, ज्ञानकाण्डमपि जीवभावं न निषेधति. स एव जीवः वैकुण्ठे मोक्षेऽपि तिष्ठति. जीवे अनुभवः परिवर्तते, अनुभवः परिणमति, किन्तु जीवभावस्तु तिष्ठति मोक्षकाले. अतएव जीवभावः सदा तिष्ठति, अतएव सत्यः इति ते मन्यन्ते. अद्वैतिनः तस्य अध्याससिद्धत्वं, तस्य अविद्यात्वं कथं निरूपयन्ति? ज्ञानेन बाध्यमा, ज्ञानेन कथं बाधन्ते ಇದು ಜ್ಞಾತವ್ಯ. ಇದು ಸಮಯೋಜಾತಃ ಶ್ವವಕ್ಷ. ಇದಲ್ಲವೇ ಮುಖ್ಯ ವಿಷಯ ಅಲ್ಲವೇ ಇದು? ಇದು ಈಗ ಸಮಯೋಜಾತಃ ಶ್ವವಕ್ಷಾಮಿ ಏತತ್. ಈಗ ಸಿದ್ಧಾಂತಿನಃ ಪರಿಹಾರವಾಕ್ಯ ಏತದುತ್ತರಂ ಆಯಾತಿ, ಏತದುತ್ತರಂ ಸಿದ್ಧಾಂತಿ ಪರಿಣಾಮವಾಕ್ಯ ಏತದುತ್ತರಂ ಆಯಾತಿ ಶ್ವವಕ್ಷಾಮಿ. ಓಂ ಶಾಂತಿ ಶಾಂತಿ ಶಾಂತಿ. ಓಂ.